श्रीमद्भगवद्गीता अध्यायं राजविद्याराजगुह्ययोग ॐ नमो भगवते वासुदेवाय श्रीभगवानुवाच इदं तु दे, दे प्रवक्ष्याम्यन सुयमे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्ष्यसेयशुभान् राजविद्याराजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षापगमं धर्म्यं सुसुखं कर्तुमव्ययम् अश्रद्धादानपुरुषा धर्मस्यास्य परं तवाम् अप्राप्य मां निवर्तन्ते मृत्युसंसारवद्मनि मया तदमिदं सर्वं जगदव्यक्तमुक्तिनां मस्तानि सर्वभूतानि न चाहं केशवस्तिरहं न ज भूतानि पश्य मे योगमैश्वरं भूतभृन्नज भूतस्तु ममात्मा भूतभावनहं यदाकाशस्तिरो नित्यं वायुः सर्वत्र गो तथा सर्वाणि भूतानि मस्तानि त्युवधानयां सर्वभूतानि कौन्देया प्रकृतिं यान्दिमामि गां कर्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहं प्रकृतिं सोमवष्टभ्यां विसृजामि पुनः पुनः भूतग्राममिमं कृष्णम् अवश्यं प्रकृतिर्वशां न जमां तानि कर्माणि निबन्धन् दीर्धनञ्जयाम् उदासीनवदासीनमसक्तं तेषु कर्मसु मयाध्यक्षेण प्रकृति सूयदे सजराजलं हेतुनानेन कौन्देय जगद्दि परिवर्तते अवजानन्दि मां मूढा मानुषीं तनुमाश्रितं परं भावमजानन्दो मम भूतमहेश्वरम् मोघाशमोघकर्मणो मोखा मोघज्ञानाविजेतसः राक्षसीमासुरीं चैव प्रभृतिं मोहिनीं श्रिराः महात्मानस्तु मां पार्था दैवीं प्रकृतिमाश्रिदाहं भजन् ज्ञात्वा भूदानिमव्ययं <coughs> सदतं कीर्तयन् दो मां यदं दच्छ नमस्यं नमस्यन्दच्छ मां भक्त्या नित्ययुक्तामुपासतिं ज्ञानयज्ञेन चाप्यन्ये यजन्तु मामुपासतिं एकत्वेन पृथक्त्वेन बहुधा विश्वतोमुखम् अहं क्रदुरहं यज्ञं स्वदाहमहमौषधं मन्द्रोहमहमेवाज्यमहमग्निरहं हुदं पिताहमस्य जगदु मादा दादापितामहं वेद्यं पवित्र ओङ्कारं युक्साम यजुदेवजां यतिर्भर्ता प्रभुसाक्षी निवासशरणं सुहन् प्रभवप्रलयस्थानं निदानं बीजमव्ययम् तवाम्यहमहं वर्षं निगृह्णामि सृजाम्यचाम् अमृतं चैव मृत्युच्च सदसच्चाहमर्जुनं त्रैविद्या मां सोमपा पूतपावा यज्ञैरिष्ट्वा दृष्ट्वा स्वग्गतिं प्रार्थयन्ति हे पुण्यमासाद्य सुरेन्द्रलोगाम् अश्नन्ति दिव्यान् दिविदेवभोगान् तेदं भुक्त्वा स्वर्गरोगं विशालं क्षीणे पुण्ये मर्त्यरोगं विशन्तिम् एवं त्रयीधर्ममनुप्रपन्नां गदा गतं कामकामा लभन्ते अनन्या चिन्तयन्तु मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहं ये अप्यन्यदेवता भक्ता यजन्ति श्रद्धयान्य ते अपि मामेव कौन्देय यजन्द्या विधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ताय प्रभुरेवजां न तु मामभिजानन्ति तत्त्वे तत्त्वे न दक्ष्यवन्दिं यान्दी देवव्रता देवान् पृथुं यान्दी पृथुर्व्रतां भूतानि यान्दी भूतेज्या यान्ति मध्यादिनोऽपि मां पत्रं पुष्पं फलं तूयं यूमे भक्त्या प्रयच्छतिं तदहं भक्तिपकृतम् अश्नामि प्रयदात्मनः यत्करुषि यदश्नासि यज्जुहूषि ददासि यं यत्तपस्य सि खौं देया तत्कुरुष्वा मदर्पणं शुभाशुभफलैरेवं मोक्ष्यसे कर्मबन्धनीं संन्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यसीं समोहम सर्वभूतेषु न मे द्वेष्योऽस्ति न प्रियः ये भजन्ति मां भक्त्या मयि दे तेषु चाप्यहम् अपि चेत् सुदुराचार्यो भजते मामनन्यभाम् साधुरेव स मन्तव्यां सम्यक् व्यवस्थितो हि सः क्षिप्रं भवति धर्मात्मा शाश्वच्छान्तिं निगच्छति कौन्देया प्रतिजानीहि न मे भक्ता प्रणश्यति मां हि पार्थ पार्थाव्यवाश्रित्या ये अभिस्यूपावयोनयः स्त्रियो वैश्यस्तदा शूद्रास्ते अभियान्ति परां गतिं किं पुनर्ब्रह्मणा पुण्या भक्ता राजर्शयस्तदाम् अनित्यमसुखं लोकमिमं प्राप्य भजस्व मां मन्मना भवमद्भक्तो मद्याजीमां नमस्कुरु मामे वैश्यस्य युक्तैवम् आत्मानं मत्परायणः ॐ तत्सत् इति श्रीमद्भगवद्गीतासुपनिषल्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजविद्याराजगुह्ययोगो नाम नवमोऽध्यायः ॐ शान्ति शान्ति शान्तिः